श्रीवेंकटेश्वर वज्र कवच स्तोत्रम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेंकटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेंकटेशशिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु। य एतद्वज्रकवच मभेद्यं वेंकटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेंकटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेंकटेशशिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु। य एतद्वज्रकवच मभेद्यं वेंकटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेंकटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेंकटेशशिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु। य एतद्वज्रकवच मभेद्यं वेंकटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेंकटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेंकटेशशिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया
देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः सह प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः सह प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः सह प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्।
सहस्रशीर्षा पुरुषो वेङ्कटेशशिरोवतु प्राणैः प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम् सहस्रशीर्षा पुरुषो वेङ्कटेशशिरोवतु प्राणैः प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम् सहस्रशीर्षा पुरुषो वेङ्कटेशशिरोवतु प्राणैः प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम् सहस्रशीर्षा पुरुषो वेङ्कटेशशिरोवतु प्राणैः प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु
सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः सह प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः सह प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः सह प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः सह प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया
देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्। सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम्।
सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम् सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं वन्दे कवचमुत्तमम् सहस्रशीर्षा पुरसो वेङ्कटेशशिरोवतु प्राणैः प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट्सुतानाथ आत्मनं मे सदावतु देवदेवोत्तमः पाया देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मगाम्बाजानिरीश्वरः पालयेन्मामकाकर्म साफल्यनः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठे नित्यं मृत्युं तरति निर्भयः इति श्री वेङ्कटेश्वर वज्रकवच स्तोत्रम् श्री वेङ्कटेश्वरार्पणमस्तु। ओम श्री वेङ्कटेश्वर देवाय नमः।